ददातु अधुना मम अर्थं ददातु मम प्रयोजनमस्ति। अहं किमपि अर्थं न नीतवान्। मिथ्याभाषी खट्टारूढ। त्वं किमर्थम् उत्तेजितः भवासि? अहं मम एकं मित्रम् अर्थं ददामि स्म। अधुना सः अर्थप्रदाने अस्वीकारं करोति। सत्यमेव? आम्, अहं पुनः अनुरोधं करोमि स्म, तथापि न ददाति। स्थिर भवतु। सः तव मित्रं न, सः अतीव दुर्जनः। तक्षकस्य विषः दन्ते, मक्षिकाया विषः शिरे, वृश्चिकस्य विषः पुच्छे, दुर्जनस्य सर्व अङ्गे च। आमाम् अवगच्छामि। सः मम मित्रं न। सः दुर्जनः। सः मम मित्रं न। तथापि कः मित्रम्? मित्रस्य स्वरूपं जानितुमिच्छसि वा? आम्। परवर्तिदिने वदामि। अतएव